Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yogaha, Shlokas 39 and 40. Yesha te bhita sankhye buddhir yoge tvimam shrunu. Buddhya yukto yaya partha karma bandham prahasyasi. Neha bhikramana shosti प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् येषा ते विहिता सांख्ये येषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् हरिः ओम्।